तस्य धीराः परिजानन्ति योनिम् हरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे ददब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा सन्मसे स्त्रीश्च ते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यात्तम् इष्टं मनिशान अमुं मनिशान सर्वं मनिशान तच्छम्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं शन्नोऽस्तु द्विपदे संजदुष्पदे ॐ शान्ति शान्ति शान्तिः विष्णोर्नगं वीर्याणि प्रभोजं यः पार्थिवानि विममे रजागुंसियो अस्कभायदुत्तरगं सदस्तं विचक्रभाणत्रेजोरुगायो विष्णोरराडमसि विष्णोः पृष्ठमसि विष्णोष्णप्रेष्ठो विष्णोस्योरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवेद्वा तदस्य प्रियमभिवादो नस्य नरो यत्र देवयवो मदन्ति प्रोग्रमस्य सहि बन्धुरिता विष्णोः पदे परमे मद्वत्सः प्रदद्विष्णुस्तवदे वीर्याय